శుభమస్తు. ఉపవిశంతు. ఛాత్రాः, ఈరోజు మనం ఒక మంచి కథ చెప్తున్నాం. కథ అంటే నేను చెప్తే మీరు వినేది కాదు. నేను చెప్తాను, నేను చెప్పిన వాక్యాన్ని మీరు ఒక 20 మంది నాకు చెప్పాలి. ఆ తర్వాత రెండో వాక్యం చెప్తాను. ఆ తర్వాత మొత్తం కథ మళ్ళీ చెప్పుకుందాం. సరేనా? వినాయకః షణ్ముఖః. వినాయకः షణ్ముఖः పార్వతీ పరమేశ్వరయోः పుత్రौ. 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 వదంతి వారు చెప్తారా ఈ వాక్యం? ఎవరు చెప్తారు? వినాయకः షణ్ముఖः చ పార్వతీ పరమేశ్వరయోः పుత్రौ. వినాయకः షణ్ముఖः చ పార్వతీ పరమేశ్వరయోः పుత్రौ. ఉత్తమం. వినాయకः షణ్ముఖः చ పార్వతీ పరమేశ్వరయోः పుత్రौ. వినాయకः షణ్ముఖः చ పార్వతీ పరమేశ్వరయోः పుత్రौ. ఉత్తమం. వినాయకः షణ్ముఖः చ పార్వతీ పరమేశ్వరయోः పుత్రौ. వినాయకः షణ్ముఖः చ పార్వతీ పరమేశ్వరయోः పుత్రौ. పార్వతీ పరమేశ్వరయోः పుత్రौ. వినాయకः షణ్ముఖः చ పార్వతీ పరమేశ్వరయోः పుత్రौ. పుత్రौ. వినాయకः షణ్ముఖः చ పార్వతీ పరమేశ్వరయోः పుత్రौ. ఉత్తమం. ఏకదా నారదः కైలాసం ఆగతవాన్. ఏకదా నారదः కైలాసం ఆగతవాన్. చత్వారి పదాలు. ఏకదా నారదः కైలాసం ఆగతవాన్. ఏకదా నారదः కైలాసం ఆగతవాన్. ఏకదా నారదः కైలాసం ఆగతవాన్. ఏకదా నారదः కైలాసం ఆగతవాన్. చెప్తారా? రైట్. ఉత్తమం. ఇంతకుముందు ఎవరు చెప్పలేదో వాళ్ళు చెప్పండి. వదలు. ఏకదా నారదः కైలాసం ఆగతవాన్. ఏకదా నారదः కైలాసం ఆగతవాన్. ఏకదా ఏకదా నారదः కైలాసం ఆగతవాన్. వదతి. వదతి. ఏకదా నారదः కైలాసం ఆగతవాన్. ఆగతవాన్. ఏకదా నారదः కైలాసం ఆగతవాన్. రమాదేవి. ఏకదా నారదः కైలాసం ఆగతవాన్. నారదः. మెల్లగా చెప్పండి, పారిపోతున్నారు ఎక్కడికైనా. ఏకదా నారదः కైలాసం ఆగతవాన్. అస్తు, పర్యాప్తం. ఏకదా నారదः కైలాసం ఆగతవాన్. సహ ఏకం దివ్యం ఫలం పరమశివస్య హస్తే దత్తవాన్. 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 వదతు. సహ ఏకం దివ్యం ఫలం పరమశివస్య హస్తే దత్తవాన్. సహ ఏకం దివ్యం ఫలం పరమశివస్య హస్తే దత్తవాన్. సహ ఏకం దివ్యం ఫలం హస్తే దత్తవాన్. పరమశివస్య హస్తే దత్తవాన్. సహ ఏకం దివ్యం ఫలం పరమశివస్య హస్తే దత్తవాన్. దత్తవాన్. సహ ఏకం దివ్యం ఫలం పరమశివస్య హస్తే దత్తవాన్.
दिव्यं फलम् इति वदन्तु फलं न षण्मुखः सः एकं दिव्यं फलं परमशिवस्य हस्ते दत्तवान् परमशिवस्य हस्ते दत्तवान् भवतः नाम किम् सः एकं दिव्यं फलं परमशिवस्य हस्ते दत्तवान् उत्तमम् उत्तमम् षण्मुखः पार्वती परमशिवयोः पुत्रौ एकदा नारदः कैलासम् आगतवान् एकं दिव्यं फलं परमशिवस्य हस्ते मम तु पुत्रद्वयं फलं तु एकम् एव कस्मै ददामि परमशिवः चिन्तितवान् मम तु पुत्रद्वयं फलम् एकम् एव अस्ति एकम् एव कस्मै ददामि इति परमशिवः चिन्तितवान् फलं तु एकम् एव मम तु पुत्रद्वयम् अस्ति कस्मै ददामि फलं तु एकम् एव मम तु पुत्रद्वयम् अस्ति कस्मै ददामि इति परमशिवः चिन्तितवान् फलं तु एकम् एव मम तु पुत्रद्वयम् अस्ति कस्मै ददामि इति परमशिवः चिन्तितवान् वदन्ति वा अस्तु उत्तमं वदतु फलं तु एकमेव मम तु पुत्रद्वयं कस्मै ददामि इति परमशिवः चिन्तितवान् फलम् एकमेव मम तु पुत्रद्वयं कस्मै ददामि इति परमशिवः चिन्तितवान् फलम् एकम् एव मम तु पुत्रद्वयं कस्मै ददामि इति परमशिवः चिन्तितवान् फलम् एकम् एव मम तु पुत्रद्वयं कस्मै ददामि इति परमशिवस्य चिन्तितवान् परमशिवः चिन्तितवान् फलं फलम् एकम् एव मम तु पुत्रद्वयं कस्मै ददामि इति परमशिवः चिन्तितवान् फलं तु एकम् एव मम तु पुत्रद्वयम् अस्ति कस्मै ददामि इति परमशिवः चिन्तितवान् एकां परीक्षां करोमि इति निश्चितवान् सः एकां परीक्षां करोमि इति परमशिवः निश्चितवान् एकां परीक्षां करोमि इति परमशिवः నిశ్చితవాన్ నిర్ణయించాడు ఏకాం పరీక్షాం కరోమి ఇది పరమశివః నిశ్చితవాన్ వహ వదతి భవతి వదతి వా వదతు ఏకాం పరీక్షాం కరోమి ఇది పరమశివः నిశ్చితవాన్ सः एकां परीक्षां करोमि इति परमशिवः निश्चितवान् एकां परीक्षां करोमि इति परमशिवस्य निश्चितवान् परमशिवः सः एकां परीक्षां करोमि इति परमशिवः निश्चितवान् एकां परीक्षां करोमि इति परमशिवः निश्चितवान् सः एकां परीक्षां करोमि परमशिवः निश्चितवान् सः एकां परीक्षां करोमि परमशिवः निश्चितवान् एकां परीक्षां करोमि इति परमशिवः निश्चितवान् पुत्रद्वयम् आहूय यः एतस्य लोकस्य प्रदक्षिणं कृत्वा प्रथमम् अत्र आगच्छति तस्मै एव फलं ददामि पुत्रद्वयम् आहूय
यः एतस्य लोकस्य प्रदक्षिणं कृत्वा प्रथमम् अत्र आगच्छति तस्मै एव फलं ददामि इति उक्तवान् यः एतस्य लोकस्य संपूर्ण प्रदक्षिणं कृत्वा प्रथमम् अत्र आगच्छति तस्मै एव एतत् फलं ददामि इति उक्तवान्। पुत्रद्वयम् आहूय यः एतस्य लोकस्य प्रदक्षिणं कृत्वा प्रथमम् अत्र आगच्छति तस्मै एव एतत् फलं ददामि इति उक्तवान्। षण्मुख वदति वा? पुत्रद्वयम् आहूय यः एतस्य लोकस्य प्रदक्षिणं कृत्वा प्रथमम् अत्र आगच्छति तस्मै एव एतत् फलं ददामि इति उक्तवान्। पुत्रद्वयम् आहूय यः एतस्य लोकस्य प्रदक्षिणं कृत्वा प्रथमम् अत्र आगच्छति तस्मै एव एतत् फलं ददामि इति उक्तवान्। इति परमशिवः उक्तवान्। अनन्तरम् अस्तु वयं पञ्चवाक्यानि पठितवन्तः। पञ्चवाक्यानि एकवारं वदन्तु। विनायकः षण्मुखः पार्वती परमेश्वरयोः पुत्रौ। एकदा नारदः कैलासम् आगतवान्। सः एकं दिव्यं फलं परमशिवस्य हस्ते दत्तवान्। परमशिवः मम फलम् एकम् एव, मम तु पुत्रद्वयम् अस्ति, कस्मै ददामि इति चिन्तितवान्। सः एकां परीक्षां करोमि इति निश्चितवान्। पुत्रद्वयम् आहूय यः एतस्य लोकस्य प्रदक्षिणं कृत्वा प्रथमम् अत्र आगच्छति तस्मै एव एतत् फलं ददामि इति उक्तवान्। कः वदति? प्रथमं विनायकः षण्मुखः च पार्वती परमेश्वरयोः पुत्रौ। एकदा नारदः कैलासम् आगतवान्। सः एकं दिव्यं फलं परमशिवस्य हस्ते दत्तवान्। फलम् एकम् एव, मम तु पुत्रद्वयम् अस्ति, कस्मै ददामि इति परमशिवः चिन्तितवान्। सः एकम् एव परीक्षां करोमि इति निश्चितवान्। एकां परीक्षां करोमि। पुत्रद्वयम् आहूय यः एतस्य लोकस्य प्रदक्षिणं कृत्वा प्रथमम् अत्र आगच्छति कस्मै एव एतत् फलं ददामि इति परमशिवः उक्तवान्। उत्तमम्। बालकः परमशिवः उक्तवान्। तदा अప్పుడు षण्मुखः किं कृतवान्? विनायकः किं कृतवान्? लोकस्य प्रदक्षिणं कः कृतवान्? विजयं कः प्राप्तवान् इति कथां स्वस्तन कक्षायां पठामः। अस्तु वा?